तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्तिमो जष्टनो द्वेष्टितमेकाञ्जं मे ददमः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे घामन्नमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नो वन्तु ते नो मिडयन्तु ते जन्तिमो जष्टनो द्वेष्टितमेकाञ्चं मे ददमः हरिः ॐ मा वयगुं सोमव्रते तव मनस्तनु कुविव्रतः प्रजावन्तः सचे महि एकते रुद्रभागः सस्वस्राम्बिकया तञ्जुकसुस्वाहैकते रुद्रभाग आकुस्ते पशुः अवरुद्रमधीमहजवदेवन्त्यम्बकं मा जथानो वस्य संस्कर्द्यथानः श्रेयसस्कर्द्यथानो व्यवसाय याता भेखजम भेखजङ्गवे स्वाय पुरुखाय भेखजं मा सुखं मेघाय मेघ्यै त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनं मा उर्वारुकमिव बन्धनादित्योर्मुक्षीयमामुतः एतत्ते रुद्रावसन्तेन परो मुजवतोतिः अवतत धन्वा पिनाकावसः प्रतिभासा अहिगुंसन्नः शिवोतिः त्रायुखञ्जमदग्नेः कश्यपस्य त्रायुखं मा जदेवे कुत्रायुखं तन्नो अस्तु त्रायुखं मा शिवो नामास्वधितिष्ठे पिता नमस्ते अस्तु माहिगुंसेः निवर्तयाम